अथ नवग्रह कवचम ब्रह्मोवाच शिरो मे पातु मार्तंडो कपालं रोहिणीपतिः मुखमंगारकः पातु कंठश्च सतिनन्दनः बुद्धिं जीवः सदा पातु हृदयं भृगुनन्दनः जठरं च सन्निपातु जिह्वां मे दितिनन्दनः पादौ केतुः सदा पातु वाराह सर्वांगमेव च तिथयोष्टौ दिशा पान्तु नक्षत्राणि वपुः सदा अंसौ राशिः सदा पातु योगाश्च स्थैर्यमेव च गुह्यं लिंगं सदा पातु सर्वे ग्रहाः शुभप्रदाः अडिमादीनि सर्वाणि लभते यः पठे ध्रुवम् एतान् रक्षां पठेद् यस्तु भक्त्या सा प्रयतः सुधीः सा चिरायुः सुखी पुत्री रणे चा विजयी भवेत् अपुत्रो लभते पुत्रन् धनार्थी धनमाप्नुयात् दारार्थी लभते भार्यान् सुरूपान् सुमनोहरान् रोगी रोगात् प्रमुच्येत बद्धो मुच्येत बंधनात् जले स्थले चांतरिक्षे कारागारे विशेषतः यः करे धारये नित्यं भयं तस्य न विद्यते ब्रह्महत्या सुरापानं स्तेयं गुर्वंगनागमः सर्वपापैः प्रमुच्येत कवचस्य च धारणात् नारी वाम भुजे धृत्वा सुखैश्वर्य समन्विता काकवन्ध्या जन्मवन्ध्या मृतवस्था च या भवेत् वहवपत्या जीववत्सा कवचस्य प्रसादतः इति ग्रहयामले उत्तरखंडे नवग्रह कवचम समाप्तम्। अथ नवग्रह कवचम ब्रह्मोवाच शिरो मे पातु मार्तंडो कपालं रोहिणीपतिः मुखमंगारकः पातु कंठश्च सतिनन्दनः बुद्धिं जीवः सदा पातु हृदयं भृगुनन्दनः जठरं च सन्निपातु जिह्वां मे दितिनन्दनः पादौ केतुः सदा पातु वाराह सर्वांगमेव च तिथयोष्टौ दिशा पान्तु नक्षत्राणि वपुः सदा अंसौ राशिः सदा पातु योगाश्च स्थैर्यमेव च गुह्यं लिंगं सदा पातु सर्वे ग्रहाः शुभप्रदाः अडिमादीनि सर्वाणि लभते यः पठे ध्रुवम् एतान् रक्षां पठेद् यस्तु भक्त्या सा प्रयतः सुधीः सा चिरायुः सुखी पुत्री रणे चा विजयी भवेत् अपुत्रो लभते पुत्रन् धनार्थी धनमाप्नुयात् दारार्थी लभते भार्यान् सुरूपान् सुमनोहरान् रोगी रोगात् प्रमुच्येत बद्धो मुच्येत बंधनात् जले स्थले चांतरिक्षे कारागारे विशेषतः यः करे धारये नित्यं भयं तस्य न विद्यते ब्रह्महत्या सुरापानं स्तेयं गुर्वंगनागमः सर्वपापैः प्रमुच्येत कवचस्य च धारणात् नारी वाम भुजे धृत्वा सुखैश्वर्य समन्विता काकवन्ध्या जन्मवन्ध्या मृतवस्था च या भवेत् वहवपत्या जीववत्सा
कवचस्य प्रसादतः इति ग्रहयामले उत्तरखंडे नवग्रह कवचम समाप्तम। अथ नवग्रह कवचम ब्रह्मोवाच शिरो मे पातु मार्तंडो कपालम रोहिणी पतिः मुखमंगारकः पातु कंठश्च सतीनन्दनः बुद्धिं जीवः सदा पातु हृदयं भृगुनन्दनः जठरं च सनिः पातु जीवां मेदिति नन्दनः पादौ केतुः सदा पातु वाराह सर्वांगमेव च तिथयोष्टौ दिशा पान्तु नक्षत्राणि वपुः सदा अंसौ राशिः सदा पातु योगाश्च स्थैर्यमेव च गुह्यं लिंगं सदा पातु सर्वे ग्रहाः शुभप्रदाः अडिमादीनि सर्वाणि लभते यः पठे ध्रुवम् एतान् रक्षां पठेद्यस्तु भक्त्या सा प्रयतः सुधीः सा चिरायुः सुखी पुत्री रणे चा विजयी भवेत् अपुत्रो लभते पुत्रन् धनार्थी धनमाप्नुयात् दारार्थी लभते भार्यान् सुरूपान् सुमनोहरान् रोगी रोगात् प्रमुच्येत बद्धो मुच्येत बंधनात् जले स्थले चांतरिक्षे कारागारे विशेषतः यः करे धारये नित्यं भयं तस्य न विद्यते ब्रह्महत्या सुरापानं स्तेयं गुर्वंगनागमः सर्वपापैः प्रमुच्येत कवचस्य च धारणात् नारी वाम भुजे धृत्वा सुखैश्वर्य समन्विता काकवन्ध्या जन्मवन्ध्या मृतवस्था च या भवेत् वहवपत्या जीववत्सा कवचस्य प्रसादतः इति ग्रहयामले उत्तरखंडे नवग्रह कवचम समाप्तम। अथ नवग्रह कवचम ब्रह्मोवाच शिरो मे पातु मार्तंडो कपालम रोहिणी पतिः मुखमंगारकः पातु कंठश्च सतीनन्दनः बुद्धिं जीवः सदा पातु हृदयं भृगुनन्दनः जठरं च सनिः पातु जीवां मेदिति नन्दनः पादौ केतुः सदा पातु वाराह सर्वांगमेव च तिथयोष्टौ दिशा पान्तु नक्षत्राणि वपुः सदा अंसौ राशिः सदा पातु योगाश्च स्थैर्यमेव च गुह्यं लिंगं सदा पातु सर्वे ग्रहाः शुभप्रदाः अडिमादीनि सर्वाणि लभते यः पठे ध्रुवम् एतान् रक्षां पठेद्यस्तु भक्त्या सा प्रयतः सुधीः सा चिरायुः सुखी पुत्री रणे चा विजयी भवेत् अपुत्रो लभते पुत्रन् धनार्थी धनमाप्नुयात् दारार्थी लभते भार्यान् सुरूपान् सुमनोहरान् रोगी रोगात् प्रमुच्येत बद्धो मुच्येत बंधनात् जले स्थले चांतरिक्षे कारागारे विशेषतः यः करे धारये नित्यं भयं तस्य न विद्यते ब्रह्महत्या सुरापानं स्तेयं गुर्वंगनागमः सर्वपापैः प्रमुच्येत कवचस्य च धारणात् नारी वाम भुजे धृत्वा सुखैश्वर्य समन्विता
काकवंध्या जन्मवंध्या मृतवस्था च या भवेत् वहवपत्या जीववत्सा कवचस्य प्रसादतः इति। ग्रहयामले उत्तरखंडे नवग्रह कवचम समाप्तम्। अथ नवग्रह कवचम्। ब्रह्मोवाच शिरो मे पातु मार्तंडो कपालं रोहिणी पतिः मुखमंगारकः पातु कंठश्च शशिनन्दनः। बुद्धिंजीवः सदा पातु हृदयं भृगुनन्दनः। जठरञ्च सनिः पातु जिह्वां मे दितिनन्दनः। पादौ केतुः सदा पातु वाराह सर्वांगमेव च। तिथयोष्टौ दिशा पान्तु नक्षत्राणि वपुः सदा। अंसौ राशिः सदा पातु योगाश्च स्थैर्यमेव च। गुह्यं लिंगं सदा पातु सर्वे ग्रहाः शुभप्रदाः। अडिमादीनि सर्वाणि लभते यः पठे ध्रुवम्। एतान् रक्षां पठेद् यस्तु भक्त्या सा प्रयतः सुधिः। सा चिरायुः सुखी पुत्री रणे चा विजयी भवेत्। अपुत्रो लभते पुत्रन् धनार्थी धनमाप्नुयात्। दारार्थी लभते भार्यान् सुरूपान् सुमनोहरान्। रोगी रोगात् प्रमुच्येत बद्धो मुच्येत बंधनात्। जले स्थले चांतरिक्षे कारागारे विशेषतः। यः करे धारये नित्यं भयं तस्य न विद्यते। ब्रह्महत्या सुरापानं स्तेयं गुर्वंगनागमः। सर्वपापैः प्रमुच्येत कवचस्य च धारणात्। नारी वाम भुजे धृत्वा सुखैश्वर्य समन्विता। काकवंध्या जन्मवंध्या मृतवस्था च या भवेत्। वहवपत्या जीववत्सा कवचस्य प्रसादतः इति। ग्रहयामले उत्तरखंडे नवग्रह कवचम समाप्तम्। अथ नवग्रह कवचम्। ब्रह्मोवाच शिरो मे पातु मार्तंडो कपालं रोहिणी पतिः मुखमंगारकः पातु कंठश्च शशिनन्दनः। बुद्धिंजीवः सदा पातु हृदयं भृगुनन्दनः। जठरञ्च सनिः पातु जिह्वां मे दितिनन्दनः। पादौ केतुः सदा पातु वाराह सर्वांगमेव च। तिथयोष्टौ दिशा पान्तु नक्षत्राणि वपुः सदा। अंसौ राशिः सदा पातु योगाश्च स्थैर्यमेव च। गुह्यं लिंगं सदा पातु सर्वे ग्रहाः शुभप्रदाः। अडिमादीनि सर्वाणि लभते यः पठे ध्रुवम्। एतान् रक्षां पठेद् यस्तु भक्त्या सा प्रयतः सुधिः। सा चिरायुः सुखी पुत्री रणे चा विजयी भवेत्। अपुत्रो लभते पुत्रन् धनार्थी धनमाप्नुयात्। दारार्थी लभते भार्यान् सुरूपान् सुमनोहरान्। रोगी रोगात् प्रमुच्येत बद्धो मुच्येत बंधनात्। जले स्थले चांतरिक्षे कारागारे विशेषतः। यः करे धारये नित्यं भयं तस्य न विद्यते। ब्रह्महत्या सुरापानं स्तेयं गुर्वंगनागमः। सर्वपापैः प्रमुच्येत
कवचस्य च धारणात् नारी वाम भुजे धृत्वा सुखैश्वर्य समन्विता काकवन्ध्या जन्मवन्ध्या मृतवस्था च या भवेत् वहवपत्या जीववत्सा कवचस्य प्रसादतः इति ग्रहयामले उत्तरखंडे नवग्रह कवचम समाप्तम। अथ नवग्रह कवचम। ब्रह्मोवाच शिरो मे पातु मार्तंडो कपालम रोहिणी पतिः मुखमंगारकः पातु कंठश्च सतिनन्दनः बुद्धिं जीवः सदा पातु हृदयं भृगुनन्दनः जठरं च सन्निपातु जीवां मे दिति नन्दनः पादौ केतुः सदा पातु वाराह सर्वांगमेव च तिथयोष्टौ दिशः पान्तु नक्षत्राणि वपुः सदा अंसौ राशिः सदा पातु योगाश्च स्थैर्यमेव च गुह्यं लिंगं सदा पातु सर्वे ग्रहाः शुभप्रदाः अडिमादीनि सर्वाणि लभते यः पठे ध्रुवम् एतान् रक्षां पठेद्यस्तु भक्त्या सा प्रयतः सुधिः सा चिरायुः सुखी पुत्री रणे चा विजयी भवेत् अपुत्रो लभते पुत्रन् धनार्थी धनमाप्नुयात् दारार्थी लभते भार्यान् सुरूपान् सुमनोहरान् रोगी रोगात् प्रमुच्येत बद्धो मुच्येत बंधनात् जले स्थले चांतरिक्षे कारागारे विशेषतः यः करे धारये नित्यं भयं तस्य न विद्यते ब्रह्महत्या सुरापानं स्तेयं गुर्वंगनागमः सर्वपापैः प्रमुच्येत कवचस्य च धारणात् नारी वाम भुजे धृत्वा सुखैश्वर्य समन्विता काकवन्ध्या जन्मवन्ध्या मृतवस्था च या भवेत् वहवपत्या जीववत्सा कवचस्य प्रसादतः इति ग्रहयामले उत्तरखंडे नवग्रह कवचम समाप्तम। अथ नवग्रह कवचम। ब्रह्मोवाच शिरो मे पातु मार्तंडो कपालम रोहिणी पतिः मुखमंगारकः पातु कंठश्च सतिनन्दनः बुद्धिं जीवः सदा पातु हृदयं भृगुनन्दनः जठरं च सन्निपातु जीवां मे दिति नन्दनः पादौ केतुः सदा पातु वाराह सर्वांगमेव च तिथयोष्टौ दिशः पान्तु नक्षत्राणि वपुः सदा अंसौ राशिः सदा पातु योगाश्च स्थैर्यमेव च गुह्यं लिंगं सदा पातु सर्वे ग्रहाः शुभप्रदाः अडिमादीनि सर्वाणि लभते यः पठे ध्रुवम् एतान् रक्षां पठेद्यस्तु भक्त्या सा प्रयतः सुधिः सा चिरायुः सुखी पुत्री रणे चा विजयी भवेत् अपुत्रो लभते पुत्रन् धनार्थी धनमाप्नुयात् दारार्थी लभते भार्यान् सुरूपान् सुमनोहरान् रोगी रोगात् प्रमुच्येत बद्धो मुच्येत बंधनात् जले स्थले चांतरिक्षे कारागारे विशेषतः यः करे धारये नित्यं भयं तस्य न विद्यते
ब्रह्महत्यासुरापानं स्तेयं गुरुवंगनागमः सर्वपापैः प्रमुच्येत कवचस्य च धारणात् नारी वाम भुजे धृत्वा सुखैश्वर्य समन्विता काकवन्ध्या जन्मवन्ध्या मृतवस्था च या भवेत् वहवपत्या जीववत्सा कवचस्य प्रसादतः इति ग्रहयामले उत्तरखंडे नवग्रह कवचम समाप्तम। अथ नवग्रह कवचम। ब्रह्मोवाच शिरो मे पातु मार्तंडो कपालम रोहिणी पतिः मुखमंगारकः पातु कंठश्च सतिनन्दनः बुद्धिं जीवः सदा पातु हृदयं भृगुनन्दनः जठरञ्च सनिहि पातु जिह्वां मे दितिनन्दनः पादौ केतुः सदा पातु वाराह सर्वांगमेव च तिथयोष्टौ दिशा पान्तु नक्षत्राणि वपुः सदा अंसौ राशिः सदा पातु योगाश्च स्थैर्यमेव च गुह्यं लिंगं सदा पातु सर्वे ग्रहाः शुभप्रदाः अडिमादीनि सर्वाणि लभते यः पठे ध्रुवम् एतान् रक्षां पठेद् यस्तु भक्त्या सा प्रयतः सुधीः सा चिरायुः सुखी पुत्री रणे चा विजयी भवेत् अपुत्रो लभते पुत्रन् धनार्थी धनमाप्नुयात् दारार्थी लभते भार्यान् सुरूपान् सुमनोहरान् रोगी रोगात् प्रमुच्येत बद्धो मुच्येत बंधनात् जले स्थले चांतरिक्षे कारागारे विशेषतः यः करे धारये नित्यं भयं तस्य न विद्यते ब्रह्महत्यासुरापानं स्तेयं गुरुवंगनागमः सर्वपापैः प्रमुच्येत कवचस्य च धारणात् नारी वाम भुजे धृत्वा सुखैश्वर्य समन्विता काकवन्ध्या जन्मवन्ध्या मृतवस्था च या भवेत् वहवपत्या जीववत्सा कवचस्य प्रसादतः इति ग्रहयामले उत्तरखंडे नवग्रह कवचम समाप्तम। अथ नवग्रह कवचम। ब्रह्मोवाच शिरो मे पातु मार्तंडो कपालम रोहिणी पतिः मुखमंगारकः पातु कंठश्च सतिनन्दनः बुद्धिं जीवः सदा पातु हृदयं भृगुनन्दनः जठरञ्च सनिः पातु जिह्वां मे दितिनन्दनः पादौ केतुः सदा पातु वाराह सर्वांगमेव च तिथयोष्टौ दिशा पान्तु नक्षत्राणि वपुः सदा अंसौ राशिः सदा पातु योगाश्च स्थैर्यमेव च गुह्यं लिंगं सदा पातु सर्वे ग्रहाः शुभप्रदाः अडिमादीनि सर्वाणि लभते यः पठे ध्रुवम् एतान् रक्षां पठेद् यस्तु भक्त्या सा प्रयतः सुधीः सा चिरायुः सुखी पुत्री रणे चा विजयी भवेत् अपुत्रो लभते पुत्रन् धनार्थी धनमाप्नुयात् दारार्थी लभते भार्यान् सुरूपान् सुमनोहरान् रोगी रोगात् प्रमुच्येत बद्धो मुच्येत बंधनात् जले स्थले चांतरिक्षे
कारागारे विशेषतः यः करे धारये नित्यं भयं तस्य न विद्यते ब्रह्महत्यासुरापानं स्तेयं गुर्वंगनागमः सर्वपापैः प्रमुच्येत कवचस्य च धारणात् नारी वाम भुजे धृत्वा सुखैश्वर्य समन्विता काकवन्ध्या जन्मवन्ध्या मृतवस्था च या भवेत् वहवपत्या जीववत्सा कवचस्य प्रसादतः इति ग्रहयामले उत्तरखंडे नवग्रह कवचम समाप्तम्। अथ नवग्रह कवचम्। ब्रह्मोवाच शिरो मे पातु मार्तंडो कपालं रोहिणीपतिः मुखमंगारकः पातु कंठश्च सतिनन्दनः बुद्धिं जीवः सदा पातु हृदयं भृगुनन्दनः जठरं च सन्निपातु जिह्वां मे दितिनन्दनः पादौ केतुः सदा पातु वाराह सर्वांगमेव च तिथयोष्टौ दिशा पान्तु नक्षत्राणि वपुः सदा अंसौ राशिः सदा पातु योगाश्च स्थैर्यमेव च गुह्यं लिंगं सदा पातु सर्वे ग्रहाः शुभप्रदाः अडिमादीनि सर्वाणि लभते यः पठे ध्रुवम् एतान् रक्षां पठेद् यस्तु भक्त्या सा प्रयतः सुधिः सा चिरायुः सुखी पुत्री रणे चा विजयी भवेत् अपुत्रो लभते पुत्रन् धनार्थी धनमाप्नुयात् दारार्थी लभते भार्यान् सुरूपान् सुमनोहरान् रोगी रोगात् प्रमुच्येत बद्धो मुच्येत बंधनात् जले स्थले चांतरिक्षे कारागारे विशेषतः यः करे धारये नित्यं भयं तस्य न विद्यते ब्रह्महत्यासुरापानं स्तेयं गुर्वंगनागमः सर्वपापैः प्रमुच्येत कवचस्य च धारणात् नारी वाम भुजे धृत्वा सुखैश्वर्य समन्विता काकवन्ध्या जन्मवन्ध्या मृतवस्था च या भवेत् वहवपत्या जीववत्सा कवचस्य प्रसादतः इति ग्रहयामले उत्तरखंडे नवग्रह कवचम समाप्तम्। जो साधक नित्य प्रति इस नवग्रह कवच का पाठ करता है तो आदित्यादि नवग्रह देवता जो रोगी है उसको रोगों से मुक्त करते हैं तथा उसके संपूर्ण मनोकामनाओं को पूर्ण करते हैं, साथ ही उसकी हर तरफ से रक्षा करते हैं। पूरा वीडियो देखने के लिए धन्यवाद। चैनल को सब्सक्राइब अवश्य करें, साथ ही बेल आइकन प्रेस करें एवं कमेंट बॉक्स में अपनी राय अवश्य दें। मिलते हैं अगली वीडियो में, तब तक के लिए जय श्री कृष्ण, जय श्री राधे।